श्री कृष्ण परब्रह्माणे नमः ओम श्री कृष्ण परब्रह्माणे नमः श्रीमद् भगवद्गीता श्रीमद् भगवद्गीता अष्टादशो क्षसन्न्यासयोगः मोक्षसन्न्यासयोगः श्रीभगवानुवाच श्रीभगवानुवाच निश्चयं शृणु मे तत्र निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा त्यागे भरतसत्तमा त्यागो हि पुरुषव्याघ्र त्यागो हि पुरुषव्याघ्र त्रिवितः सम्प्रकीर्तितः त्रिविदः सम्प्रकीर्तितः निश्चयम् शृणु मे तत्र त्यागे भरतसत्तमा निश्चयम् शृणु मे तत्रत्यागे भरतसत्तमा त्यागो हि पुरुषव्याघ्र त्रिविदस् सम्प्रकीर्तितः त्यागो हि पुरुषव्याघ्र त्रिविदस्सम्प्रकीर्तितः निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा त्यागो हि पुरुषव्याघ्र त्रिविदस्सम्प्रकीर्तितः निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः तपः कर्मा त्याज्यङ्कार्यमेव तत् न त्याज्यम् कार्यमेव तत् यज्ञोदानन्तपश्चैव यज्ञोदानन्तपश्चैव पावनानि मनीषिणाम् पावनानि मनीषिणाम् यज्ञदानस्तपः कर्म न त्याज्यम् यज्ञदानतपः तपः कर्म न त्याज्यम् कार्यमेव तत् यज्ञोदानन्तपश्चैव पावनानि मनीषिणाम् यज्ञोदानन्तपश्चैव पावनानि मनीषिणाम् यज्ञदानस्तपःकर्म न त्याज्यम् कार्यमेव तत् यज्ञो यज्ञोदानन्तपश्चैव पावनानि मनीषिणा यज्ञदानतपः कर्म न त्याज्यम् कार्यमेव तत् यज्ञोदानन्तपश्चैव पावनानि मनीषिणाम् एतान्यपि तु कर्माणि एतान्यपि तु कर्माणि सङ्गं त्यक् फलानि च सङ्गम् त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम् निश्चितं मतमुत्तमम् एतान्यपि तु कर्माणि सङ्गम् त्यक्त्वा फलानि च एतान्यपि तु कर्माणि सङ्गन् फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम् कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम् एतान्यपि तु कर्माणि सङ्गं फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम् एतान्यपि तु कर्माणि सङ्गन् त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम् नियतत्य तु सन्न्यासः नियतत्यतु संन्यासः कर्मणो नोपपद्यते कर्मणो नोपपद्यते मोहातस्य परित्यागः मोहातस्य परित्यागः तामसः परिकीर्तितः तामसः परिकीर्तितः नियतत्यतु सन्न्यासः कर्मणो नोपत् नियतत्यतु सन्न्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्यागस्तामसः परिकीर्तितः मोहातस्य परित्यागस्तामसः परिकीर्तितः नियतत्यतु सन्न्यासः कर्मणो नोपपद्यते मोहात्तस्य परित्यागस्तामसः परिकीर्तितः नियतत्य तु सन्न्यासः कर्मणो नोपपद्यते परित्यागस्तामसः परिकीर्तितः दुःखमित्येव यत्कर्मा दुःखमित्येव यत्कर्मा कर्म

दुःखमित्येव यत्कर्मकाय क्लेशभया त्यजेत् सकृत्वा राजसन्त्यागन्नैव त्यागफलल्लभेत सकृत्वा राजसन्त्यागन्नैव त्याग फलल्लभेत् दुःखमित्येव यत्कर्मकाय क्लेशभया त्यजेत् सकृत्वा राज सन्त्यागन्नैव त्याग फलल्लभेत् दुःखमित्येव यत्कर्मकाय क्लेश भया त्यजेत् सकृत्वा राज सन्त्यागन्नैव त्याग हरिः ॐ तत्सत् हरिः ॐ तत्सत्